బాపట్లలోని శ్రీ సువర్చల సమేత ఆంజనేయస్వామి వారి దేవాలయంలో జీర్ణోద్ధరణ కార్యక్రమాలు జరుగుతున్నాయి. పురాణ కాలక్షేప మండప శంకుస్థాపన కార్యక్రమంలో బాపట్ల శాసనసభ్యులు వేగేశన నరేంద్ర వర్మ పాల్గొన్నారు. चंद्रमाशांतिर्नक्षत्राणि शांतिरोषधयः शांतिर्वनस्पतयः शांतिः यौ शांतिर्गजः शांतिः अस्वशांतिः पूर्वकं सिद्धिर्दक्षिणं अमरगदोनि वेदप्रेणादो यजुर्वेदप्रेणादो सामवेदप्रेणादो अथर्ववेदप्रेणादो पूर्वोक्तयेवं मनवशेषणविशेषतायां सुभतिरोऽस्य कल्याण फलं ब्रह्म वर्चसमन्नाद्यम् आमा गण्यतु सावक्षसा सकं सृजपयसा तेजसा च अम्मा प्रियं प्रजानां विघ्नपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु वेदना अस्तु द्विपदे पुष्पति ॐ शान्ति शान्ति शान्तिः सहना भवतु हिरण्यवर्णां हरिणीं मातरं पुनः पितरं च प्रयस्वः त्रिगुं श्रद्धामविराजति मावहत्वभिः अस्य प्राणादपानस्यन्तश्चरतिरोचना व्यक्त्यन्महसस्वः कृतः परोपमन्युना यतवर्च